पञ्चमः सर्गः व्रतचर्याविधानं सन्दिश्य रामं नृपतिश्वोभाविन्यभिषेचने पुरोहितं समाहूय वसिष्ठमिदमब्रवीत् गच्छोपवासं काकुत्स्थं कारयाद्यतपोधना श्रेयसे राज्यलाभाय वध्वा सह यतव्रतं तथेति च स राजानमुक्त्वा वेदविदां वरः स्वयं वसिष्ठो भगवान् ययौ रामनिवेशनम् उपवासयितुं रामं मन्त्रवन्मन्त्रकोविदः ब्राह्मं रथवरं युक्तमास्थाय सुधृतव्रतः स रामभवनं प्राप्य पाण्डराभ्रघनप्रभं तिस्रः कक्ष्या रथेनैव विवेशमुनिसत्तमः तमागतमृषिं रामस्त्वरन्निव सम्भ्रमं मानयिष्यन् समानार्हं निश्चक्रामनिवेशनात् अभ्येत्यत्वरमाणश्च रथाभ्यासं मनीषिणः ततोऽवतारयामास परिगृह्य रथात् स्वयं स चैनं प्रश्रितं दृष्ट्वा सम्भाष्याभिप्रसाद्य च प्रियार्हं हर्षयन् राममित्युवाच पुरोहितः प्रसन्नस्ते पिता राम यौवराज्यमवाप्स्यसि उपवासं भवानद्य करोतु सह सीतया प्रातस्त्वामभिषेक्ता हि यौवराज्येन राधिपः पिता दशरथः प्रीत्या ययातिन्नहुषो यथा इत्युक्त्वा स तदा राममुपवासं यतव्रतं मन्त्रवत् कारयामास वैदेह्यासहितं मुनिः ततो यथावद् रामेण स राज्ञो गुरुरर्चितः अभ्यनुज्ञापकाकुत्स्थं ययौ रामनिवेशनात् सुहृद्भिस्तत्र रामोऽपि सहासीनः प्रियं वदैः सभाजितो विवेशाथ ताननुज्ञाप्य सर्वशः प्रहृष्टनरनारीकं रामवेश्म तथा बभौ यथा मत्तद्विजगणं प्रफुल्लनलिनं सरः स राजभवनप्रख्यात् तस्माद् रामनिवेशनात् निःसृज्य ददृशे मार्गं वसिष्ठो जनसंवृतं बृन्दबृन्दैरसोऽध्यायां राजमार्गाः समन्ततः बभूवुरभिसम्बाधाः कुतूहलजनैर्वृताः जनबृन्दोर्मिसङ्घर्षहर्षस्वनृतवस्तदा बभूव राजमार्गस्य सागरस्येव निस्वनः सिक्तसमृष्टरथ्या च तदहर्वनमालिनी आसीदयोध्या नगरी समुच्छ्रितगृहध्वजा तदा ह्ययोध्या निलयः सस्त्रीबालाकुलो जनः रामाभिषेककामाङ्क्षन्नाकाङ्क्षन्नुदयं रवेः प्रजालङ्कारभूतं च जनस्यानन्दवर्धनम् उत्सुको भूज्जनो द्रष्टुं तमयोध्यामहोत्सवम् एवन्तं जनसम्बाधं राजमार्गं पुरोहितः व्यूहन्निव जनौघं तं शनैर्राजकुलं ययौ सिताभ्रिशिखरप्रख्यं प्रसादमतिरुह्यसः समीयाय नरेन्द्रेण शक्रेणेव बृहस्पतिः तमागतमभिप्रेक्ष्य हित्वा राजासनं नृपः पप्रच्छ स च तस्मै तत् कृतमित्यभ्यवेदयेत् तेन चैव तदा तुल्यं सहासीनाः सभासदः आसनेभ्यः समुत्तस्थोः पूजयन्तः पुरोहितं गुरुणा त्वभ्यनुज्ञातो मनुजोघं विसृज्यतं विवेशन्तः पुरं राजा सिंहो गिरिगुहामिव तदग्रवेषप्रमदा जनाकुलं महेन्द्रवेषप्रतिमं निवेशनं विदीपयंश्चारुविवेशपार्थिवः शशीवतारागणसङ्कुलन्नभः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे व्रतचर्याविधानं नाम पञ्चमः सर्गः।